സുപ്രഭാതം. സർവേ ഉപവിശन्तु. സർവേ കുശലിനः वा? അസ്തു. भोः, कालिदासं जानन्ति वा? नवरत्नेषु एकः वर्तते। अस्तु, ईषत् भवन्तः सर्वे जानन्ति इति अहं ज्ञातवती। भारतीय शेक्स्पियर् इति प्रसिद्धः भवति कालिदासः। आचार्ये, अस्मिन् प्रयोगे दोषः विद्यते। कः दोषः? कथमेवं भवितुमर्हति? षोडशशतके विद्यमानस्य कश्चन पण्डितस्य नाम्ना पञ्चमशतके विद्यमानस्य कश्चन महापण्डितः कथं ज्ञापयितुमर्हति? कालिदासोऽयं महान् वर्तते, अनामिका सार्थवती बभूव इत्युक्त्या एव अस्माभिः अवगन्तुं शक्यते अयमेव प्रथमः अग्रगण्यः इति। एतस्य अनन्तरमेव सर्वेषां गणना कर्तव्या इति। तथापि भवती कथं शेक्स्पियर् सह तुलयति इति अहं न अवगच्छामि। न केवलं भवति, अपि तु बहुकालादारभ्य सर्वे अपि बहुषु विषयेषु एतादृशीं रीतिमेव अनुसरन्ति। एवं बहवो विषयाः सागरान्तर्गतमौक्तिकवद् वर्तते, यथा शून्यस्य आविष्कारः, भारतीय गणितशास्त्रपरम्परा, ज्योतिशास्त्रपरम्परा। लोके विद्यमानेषु ग्रन्थेषु आदिमः ग्रन्थः ऋग्वेदः। भारतीय इतिहासे विद्यमानाः महान्तः राजानः, भरणनिर्वहणं, युद्धसम्प्रदायः, विद्याभ्याससम्प्रदायः, लोकप्रसिद्धाः नलन्दा तक्षशिलादयः विश्वविद्यालयः इत्यादयः बहवो विषयाः अधुनापि अधिकांशैः जनैः न ज्ञायन्ते। एवं लोकोपकाराणां वस्तूनां विद्यमानत्वे अपि भवदुक्तेन वाक्येन अस्माकं देशस्य एवम् अस्मद् आचार्यपरम्परायाः च महिमा मौक्तिकानि इव निगूढाः एव भवन्ति।